नियतिकृत नियमरहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। पूर्वं व्यतिरेकालंकारः विचारितः। तत्र व्यतिरेकस्य लक्षणं व्यतिरेकस्य भेदाश्च प्रकाशिताः। अद्य आक्षेपः अलंकारः विभावना अलंकारश्च इति अलंकारद्वयं काव्य प्रकाश दृशा प्रतिपाद्यते। तत्र आक्षेपालंकारस्य लक्षणम् अस्ति निषेधो वक्तुमिष्टस्य यो विशेषाभिधित्सया वक्ष्यमाणोक्त विषयः स आक्षेपो द्विधा मतः। सह आक्षेपः, सह आक्षेप नामकः अलंकारः अत्र सह इति पदेन निषेधः अभिप्रेतः। तो निषेधः यः वर्तते स आक्षेपः अस्ति। अत्र निषेध शब्दः निषेधाभासपरः वर्तते। आपाततः प्रतीयते यत् निषेधः भवति, किन्तु तत्र निषेधः न भवति। कश्चन अर्थः उक्तः एव भवति, अतः निषेधाभासः आक्षेपालंकारः। सह निषेधाभासः आक्षेपः। तो कः निषेधः? तो वक्तुम इष्टस्य, वक्तुम श्रोतारं प्रति बोधयितुम अभीष्टः यः वर्तते अर्थः, विवक्षितः यः वर्तते अर्थः, तस्य विवक्षितस्य अर्थस्य यः निषेधः वर्तते स एव आक्षेपः। यदि कश्चन अर्थः विवक्षितः वर्तते तर्हि तस्य निषेधः कस्मात् भवति? तत्र हेतुः किं वर्तते? तत्र उच्यते विशेषाभिधित्सा, अभिधातुम इच्छा अभिधित्सा वर्तते। तो विशेषस्य या अभिधित्सा विशेषं प्रतिपादयितुं या वर्तते इच्छा, विशेषाभिधानेच्छा तया कंचित विशेषम अर्थम वक्तुम इच्छुः वक्ता विवक्षितस्यापि अर्थस्य क्वचन निषेधं करोति। स निषेधः वस्तुतः निषेधः न भवति, अपितु निषेधाभासे पर्यवस्यति।
तर्हि यह विशेषाभिधित्सया वक्तुम इष्टस्य अर्थस्य निषेधः वर्तते स निषेधः एव आक्षेपः। विशेष विवक्षा हेतुकः विवक्षितार्थ निषेधाभासः आक्षेपालंकारः वर्तते। अयम् आक्षेपः द्विधा भवति। क्वचन वक्ष्यमाणस्य कथयिष्यमानस्य विवक्षितस्य अर्थस्य निषेधः भवति, क्वचन च उक्तस्यैव विषयस्य निषेधः भवति। तर्हि वक्ष्यमाण विषयः उक्त विषयश्च द्विधा आक्षेपालंकारः भवति। विशेषाभिधित्सा हेतुकः वक्ष्यमान विवक्षितार्थ निषेधाभासः उक्त विवक्षितार्थ निषेधाभासः च आक्षेपः इति लक्षणं पर्यवसन्नं भवति। निषिध्यमानस्य अर्थस्य वक्ष्यमाणत्वेन उक्तत्वेन च द्वैविध्यम् अस्य अलंकारस्य स्वीकृतम्। कारिकायां प्रयुक्तं यत् पदं तस्य वृत्तौ व्याख्यानं विधीयते। वक्तुमिष्टस्य इति यदुक्तं तस्य वृत्तिः क्रियते विवक्षितस्य। तो विवक्षितः यः पदार्थः प्राकरणिकः भवति, प्रसंग प्राप्तः भवति। अतः प्राकरणिकः अर्थः त्यक्तुं न शक्यते। स प्राकरणिकः अर्थः अवश्यम् एव ग्राह्यः भवति, उपेक्षणीयः न भवति। तो प्राकरणिकत्वात् प्रस्तुतत्वात् अनुपसर्जनीय कार्यस्य यः अर्थः उपसर्जनीकर्तुं न योग्यः, उपेक्षितुं न योग्यः, उपेक्षणीयः यः पदार्थः स उपसर्जनं भवति, गौणं भवति। किंतु यः अर्थः उपेक्षणीयः न भवति तत् अनुपसर्जनं भवति। तत् उपसर्जनी कर्तुं न शक्यते। तो अनुपसर्जनी कार्यस्य अस्य फलितः अर्थः वर्तते अनुपेक्षणीयस्य, उपेक्षायाः अविषयस्य विवक्षितस्य अर्थस्य। तत्र अनुपेक्षणीयतायाः कारणं वर्तते प्राकरणिकत्वम्। तो एवं यः अर्थः प्राकरणिकः अनुपेक्षणीयः विवक्षितश्च भवति, तस्मिन् अर्थे विशेषं वक्तुं यः निषेधः वर्तते। निषेध शब्दः यत्र निषेधाभासपरः तदेव वृत्तौ निषेध इव इति इव पदप्रयोगेन सूच्यते।
तो निषेध सदृशः निषेधः, वस्तुतः न निषेधः। यह अर्थः प्राकरणिकः भवति, अतएव उपेक्षणीयः न भवति, स एव विवक्षितः भवति। तस्मिन् अर्थे कञ्चित् विशेषं धर्मं बोधयितुं तस्य अर्थस्य निषेधैव विधीयते, क्रियते। तत्र अवश्य वक्तव्यत्वम् अति प्रसिद्धत्वं च विशेषः धर्मः भवति। एवं विवक्षिते प्राकरणिके अर्थे अवश्य वक्तव्यत्वं विशेषम् अवश्य कथनीयत्वरूपं विशेषं बोधयितुम् अथवा अति प्रसिद्धत्वरूपं विषयं बोधयितुं निषेधः विधीयते। तत्र वक्ष्यमाण विषयः यः निषेधः, तो वक्ष्यमाणे विवक्षिते प्राकरणिके पदार्थे अवश्य वक्तव्यत्वं व्यञ्जनया बोधयितुं तस्य निषेधः इव भवति। एवं यह विषयः उक्तः तस्मिन् उक्ते प्राकरणिके विषये अवश्य अति प्रसिद्धत्वं बोधयितुं निषेधः विधीयते। एवं अवश्य वक्तव्यत्वम् अति प्रसिद्धत्वं वा विशेषं वक्तुं निषेधो निषेधैवजः निषेधः स वक्ष्यमाण विषयः उक्त विषयश्च भवति इति द्विधा आक्षेपः अस्ति। अस्य क्रमेण उदाहरणं दीयते। तत्र वक्ष्यमाण विषयं निषेधम् अर्थात आक्षेपालंकारम् उदाह्रियते। तत्र प्राकृतपद्यं वर्तते, एहि किंपि कियेवि कयेण इत्यादि अस्ति। अस्य प्राकृतपद्यस्य संस्कृतच्छाया विद्यते। एहि किमपि कस्यापि कृते निष्कृप भणामि अलमथ वा अविचारित कार्या रंभकारिणी म्रियतां न भनिष्यामि। अत्र काचन सखी कस्याश्चन नायिकायाः विरहातिशयं द्योतयितुं विरहातिशयं प्रतिपादयितुं वदति कि हे निष्कृप कृपायाः निष्क्रान्तः यः वर्तते स हे निष्कृप हे निर्दय नायक एहि मम समीपम् आगच्छ। अहं कस्यापि कृते नायिकायाः कृते भणामि कथयामि किंचित वक्तुम् इच्छामि। एवं सख्या नायकं प्रति कस्याश्चित् विरहिण्याः विषये उक्तं। पुनः सख्या उच्यते अलम अथवा एतावता एव अलम
मम एतावदेव कथनं पर्याप्तं न भनिष्यामि, अग्रे अहं न भनिष्यामि। सा या नायिका वर्तते सा म्रियताम्, यदि म्रियते त्वद्वियोगे तदा सा म्रियताम्, यतः सा नायिका अविचारित कार्यारंभ कारिणी वर्तते। सा बुद्धिपूर्वकं कार्यं न कृतवती, तव निर्दयत्वं तव कृतघ्नत्वं न ज्ञातवती, त्वयि सा अनुरागं कृतवती, अनुरागं धृतवती, त्वं तु निष्कृपः ताम् उपेक्षितवान्। अतः पात्रस्य परिचयः तस्याः नास्ति, कं प्रति अनुरागः करणीयः, विना विचारम् एव सा अनुरागरूपं कार्यं कृतवती। अतः अविचारितस्य पूर्वम् अविवेचितस्य कार्यस्य यः आरम्भः वर्तते, तादृशं कार्यारम्भं कर्तुं यस्याः शीलं वर्तते सा अविचारित कार्यारम्भकारिणी म्रियताम्, अहं न भनिष्यामि। अत्र वस्तुतः यद् वक्तव्यं तत् उक्तमेव, यत् त्वया विना सा मरिष्यति। किन्तु मरणरूपार्थस्य अत्र कथनेपि निषेधः प्रतिपादितः वर्तते। स निषेधः वस्तुतः नास्ति, निषेध इव वर्तते। अत्र नायिकायाः संतापातिशयः व्यङ्क्तुम् अभिलषितः वर्तते। नायिकायाः विरहजन्यः यः संतापः वर्तते सोऽतिशयितः वर्तते। तो विरहातिशयः सख्या अत्र नायकं प्रति अवश्यं वक्तव्यः अस्ति। अतः अत्र नायिका संतापातिशयः यः वर्तते स न उक्तः, किन्तु केवलम् उक्तं कि सा म्रियताम्, अहं न कथयिष्यामि। अर्थात सा त्वद्विरहे अत्यंत संतप्ता वर्तते। तो विरहातिशयः नायिकायाः संतापातिशयः अत्र विवक्षितः वर्तते, वक्तुं सा इच्छति। अतः स वक्ष्यमाणः वर्तते, स न उक्तः। अतः अत्र वक्ष्यमाण विषयः आक्षेपः वर्तते। नायिका सखी नायिकायाः विरहाति स्वयमेव वक्तुम् इच्छति। एतावदेव तस्याः वक्ष्यमाणं वर्तते कि सा त्वद्विरहे अतीव संतप्ता अस्ति। किन्तु सोऽर्थः अत्र न उक्तः। वक्ष्यमाणः यः अयं विरह संतापातिशयरूपः अर्थः स न उक्तः। अलम अथवा न भनिष्यामि इत्यादिना तस्य निषेधः कृतः। वस्तुतस्तु मरणद्वारा मरणकथनद्वारा स संतापातिशयरूपस्तु उक्तः एव।
अतः निषेधाभासः वर्तते। अत्र वक्ष्यमाणः नायिका संतापातिशयरूपः यः वर्तते, अर्थः तस्मिन् अति प्रसिद्धत्वं प्रतिपादयितुम् अत्र तथा न उक्तम् कि स तु प्रसिद्धः वर्तते कि विरहातिशयः तस्यां नायिकायां वर्तते। अतः स विरहातिशयः साक्षात् अत्र न प्रतिपादितः अपितु मरणद्वारा बोधितः। एतादृशी उक्ति वैचित्री यत्र भवति, उक्ति वैचित्र्यं यत्र भवति, तत्र वक्ष्यमाण विषयः आक्षेपालंकारः भवति। वक्ष्यमाण विषयः आक्षेपालंकारः अत्र प्राकृतपद्ये उदाहृतः वर्तते। उक्ति वैचित्र्यम् एव वस्तुतः अलंकारः भवति। कथनस्य रीतिः यदि भिन्ना क्रियते तदा अलंकारः स्वयमेव भिन्नः भवति। यथा मुखमिव चंद्रः इति उच्यते तदा उपमा भवति। मुखं चंद्रः उच्यते इव पदं न प्रयुज्यते तदा रूपकं भवति। एवं च मुखं चंद्रश्च प्रकाशते इति उच्यते, द्वयोः प्रकृतत्वं भवति तदा तु तुल्ययोगिता भवति। एवं द्वयोः एकस्य अप्रस्तुतत्वे दीपकं भवति। इदं मुखं नास्ति चंद्रः वर्तते इति अपहनुतिः भवति। एवं प्रकारेण मुखं चंद्रः इत्यत्र उक्ति वैचित्र्यम् एव अलंकार भेदः अस्ति। तथैव अत्र निषेधः वस्तुतः न भवति, निषेधाभासः अत्र विधीयते। अत्र नायिका संतापातिशय रूपः यः वर्तते विरहजनितः स वक्ष्यमाणः स नोक्तः। अत्र अवश्य वक्तव्यत्वं तस्य अभीष्टं भवति। उक्त विषयस्य यत्र निषेधाभासः तस्य उदाहरणं दत्तं। ज्योत्स्नामौक्तिकदाम चन्दनरसः शीतांशुकान्तद्रवः कर्पूरं कदली मृणालबलयान्यम्भोजिनी पल्लवाः अन्तरमानसमाः त्वया प्रभवता तस्याः स्फुलिङ्गोत्कर व्यापाराय भवन्ति हन्त किमने नोक्तेन न ब्रूमहे। अत्रापि काचन नायिका काचन सखी कस्याश्चन विरहिण्याः नायिकायाः अवस्थां नायकं प्रति वर्णयति कि हे नायक, त्वं निष्ठुरः निष्कृपः त्वद्विरह व्यथमानायाः तव प्रियायाः का दशा वर्तते इति श्रूयताम्। तस्याः कृते तस्याः नायिकायाः कृते स्फुलिंगोत्कर व्यापाराय भवन्ति। स्फुलिंगाः ये सन्ति, अग्निकणाः ये सन्ति, तेषां यः स्फुलिंगानाम् उत्करः समूहः तद्व्यापाराय स्फुलिंग व्यापाराय प्रभवन्ति। अर्थात स्फुलिंगाकाराः यज्ञिकराकाराः प्रतीयन्ते भवन्ति
तस्याः नायिकायाः कृते तत्र दुःखं प्रकटीक्रियते अंतरमानसम् आह। तस्याः मानसस्य अन्तः मध्ये अंतरमानसम्, तस्याः नायिकायाः मनसः अन्तः स्फुलिंगायन्ते येते स्फुलिंगवत् आभासन्ते अग्निकणवत् भाषन्ते के पदार्था तर्हि उक्तम ज्योत्स्ना अर्थात चंद्रिका, मौक्तिकदाम माने मुक्तामाला, चंदनरसः, शीतांशुकान्तद्रवः शीतांशुकान्तः, चंद्रकान्तप्रस्तरः यह चंद्रकिरण संपर्केण द्रवति। तो चंद्रकांत मने यह द्रवः वर्तते सह कर्पूरम कदलीजा वर्तते एवं मृणाल बलयानी यानी सन्ति कमल नाल कंकणानि जानी सन्ति एवं अंभोजिनी पल्लवाः कमलिन्याः ये पल्लवाः सन्ति। एते पदार्थाः यद्यपि लोके शैत्यदानत्वेन शांति प्रदायकत्वेन शामकत्वेन प्रसिद्धाः। ज्योत्स्नादयः पदार्थाः शीतलतां प्रयच्छन्ति, संताप हराणि एतानि सन्ति ज्योत्स्नादीनि वस्तूनि। किंतु विरह दशायां विरहिण्याः कृते एतानि सर्वाणि अग्नि कणायन्ते। अग्निकणाः स्फुलिंगाः यथा दहन्ति तथैव एते सर्वे श्रवणमात्रेणैव तस्याः मानसं दहन्ति संतापयन्ति इति एतादृशी तस्याः नायिकायाः अवस्था वर्तते। ज्योत्स्नादयः तस्याः कृते अग्निकणवत् भान्ति, अग्निकणवत् दहन्ति। पुनः उच्यते अथवा हन्त अनेन उक्तेन किं न ब्रूमहे, वयं न ब्रूमहे। यद्यपि यत्र एका एव वर्तते सखी या नायिकां प्रति कथयति, नायकं प्रति कथयति, तो अहं न ब्रुवे इति वक्तव्यम् आसीत्। किन्तु अस्मदो द्वयोश्च इति पाणिनि सूत्रेण एकस्मिन्नपि बहुवचनं भवति, अतः वयं न ब्रूमहे अर्थात अहं न वदामि, अहं न कथयिष्यामि। एवं अन्ते निषेधः कृतः। पूर्वं तु सर्वम् उक्तम् एव। ज्योत्स्नादयः यावन्तः सुखकराः ये पदार्थाः सन्ति ते सर्वे तस्याः मनसि दाहकाः सन्ति, दाहं जनयन्ति इति यत् वक्तव्यं वर्तते, विवक्षितं वर्तते प्राकरणिकं तत् उक्तं। किन्तु तस्यैव उक्तस्य निषेधः कृतः। अथवा अनेन उक्तेन किं फलं स्यात्, किं प्रयोजनं स्यात्। त्वं तु निष्ठुरः निष्कृपः सर्वं जानन्नपि ताम् उपेक्षसे, अतः न ब्रूमहे। तो उक्तस्य यत्र निषेधः वस्तुतः नास्ति, निषेधाभासः वर्तते। तत्र विशेषः अर्थः यत्र द्योतयितुम् उक्तः स विशेषः अर्थः वर्तते अति प्रसिद्धत्वम्। नायिकायाः तव विरहिण्याः नायिकायाः कीदृशी दशा वर्तते एतत्तु प्रसिद्धं वर्तते, त्वमपि जानासि, तथापि तां त्वम् उपेक्षसे इति विशेषम अर्थम प्रतिपादयितुम् अति प्रसिद्धत्वं विरहिण्याः दशायाः अति प्रसिद्धिः या वर्तते तां
अतिप्रसिद्धत्वं बोधयितुम् अत्र उक्तस्य अर्थस्य निषेधः कृतः। एवं यत्र वक्ष्यमाणस्य विषयस्य अवश्य वक्तव्यत्वं द्योतयितुम् उक्तस्य विषयस्य अतिप्रसिद्धत्वं प्रतिपादयितुं व्यञ्जनया बोधयितुं यः निषेधाभासः असौ निषेधाभासः आक्षेपालंकारः उच्यते इति प्रतिपादितम्। एवं निषेधः यत्र वस्तुतः न अपितु निषेधस्य आभासः वर्तते तर्हि एतत् लक्षणं पर्यवसन्नं विशेषाभिधान प्रयोजनकः विवक्षितस्य वक्ष्यमाणस्य उक्तस्य वा विषयस्य निषेधाभासः आक्षेपालंकारः भवति। एवं आक्षेपालंकारः मम्मटेन विचारितः। अग्रे प्रसिद्धः अलंकारः वर्तते विभावना। अत्र विभावनायाः लक्षणं प्रसिद्धं वर्तते। कारणाभावेपि कार्यस्य उत्पत्तिः अत्र वर्ण्यते। वस्तुतः वर्ण्यते न तु वस्तुतः कारणं विना किंचित कार्यं संभवति। केवलं कथनं भवति यत् कार्यं विना अत्र कारणं विना यत्र कार्यं जातम् इति कथनम् एव केवलं ज्ञापनम् एव भवति, ज्ञप्तिः एव भवति। एतन्न निश्चेयं भवति यत् अत्र कार्यं यत् उत्पन्नं तस्य कारणम् एव नास्ति। यदि वस्तुतः कारणम् एव न भवेत् तर्हि वास्तविक कारणाभावे कार्योत्पत्तिः या उच्यते तत्र कवेः उन्मत्त प्रलापित्वं स्यात्, उन्मत्त प्रलापः भवेत्। अतः कारणं तु यत्र भवति यस्मात् कारणात् कार्यं भवति, किन्तु उक्तिः तथा भवति यदत्र कारणं नास्ति तथापि कार्यं जातं। वस्तुतः एकस्यैव कार्यस्य अनेकानि कारणानि क्वचन त्रिणारणीवणिन्यायेन भवन्ति। तत्र कारणान्तरं तु तिष्ठति, तस्मात् कारणात् कार्यं भवति। किन्तु कविः स्वकथनरीतौ कस्यचित् कारणस्य अभावं प्रतिपादयति, पुनः कार्यस्य उत्पत्तिं च कथयति। विभावनालंकारः विरोधमूलकः वर्तते, विरोधाभासमूलकः। केचन अलंकाराः सादृश्यमूलकाः यथा उपमादयः उत्प्रेक्षादयः, तत्र पर्यन्ते सादृश्यं पर्यवस्यति, सादृश्यं भवति। किन्तु विभावना विशेषोक्तिः विरोधाभासः असंगतिः अधिकम् इत्यादयः अलंकाराः सन्ति यत्र विरोधः पूर्वं प्रतीयते किन्तु तत्र विरोधः न भवति। विरोधमूलकत्वात् विभावनालंकारेपि अत्र पूर्वं विरोधाय आभासते। कस्यचित् कारणस्य अभावः उच्यते, कारणाभावेपि कार्यस्य प्रकाशनं क्रियते, कार्यस्य कथनम् अत्र भवति। तत्र कार्योत्पत्तिः या वर्तते, कार्यस्य यत् भवनम् अस्ति तत्र तु हेत्वन्तरं तिष्ठति एव।
अन्यथा तु कारणाभावे कार्यसत्वं यदि स्यात् तर्हि तदभावे तत्सत्वम् इति व्यतिरेक व्यभिचारः समापद्येत। काव्ये विश्वासः कस्यचन न भवेत्, उन्मत्त प्रलापः स्यात्। अत्र मम्मटेन उक्तं क्रियायाः प्रतिषेधेऽपि फल व्यक्तिः विभावना। हेतुरूपाया वर्तते क्रिया, तस्याः हेतुरूप क्रियायाः निषेधे सत्यपि तस्य तत्फल प्रकाशनम्। तस्याः क्रियायाः फलस्य यत् भवति प्रकाशनं, ज्ञापनं, बोधनं, तत् बोधनं विभावना वर्तते। अत्र कारिकायां क्रियापदं प्रयुक्तम्, हेतुपदं कारणपदं साक्षात् नोक्तम्। अत्र क्रियाशब्दः क्रियते अनया इति क्रिया इति व्युत्पत्त्या कारणपरः हेतुपरः वर्तते। अन्यैः आलंकारिकैः उक्तं यत् कारणं विनापि कार्योत्पत्तिः विभावना उच्यते। तत्र कारणपदं हेतुपदं च प्रयुक्तं, किन्तु मम्मटेन यत्र कारिकायां कारणपदं न प्रयुज्य क्रिया इति पदं प्रयुक्तं, तत्र रहस्यं वर्तते। मम्मटः वस्तुतः वैयाकरण सिद्धान्तावलम्बी अस्ति। अतएव चतुष्टयी शब्दानां प्रवृत्तिः इति महाभाष्यकारं सप्रमाणत्वेन स्वीकरोति। एवं विभावनालंकारेपि अत्र क्रियापदं प्रयुज्य सूचयति यत् अयं व्याकरण सिद्धान्तम् अनुसृत्य विभावनालंकारस्य लक्षणं प्रतिपादयति। माणिक्यचन्द्रादयः टीकाकाराः वदन्ति यत् वैयाकरणमते क्रिया एव वस्तुतः हेतुः वर्तते, कारणं वर्तते। द्रव्यगुणादयः ये सन्ति, तो द्रव्यादयः तदैव किंचित कार्यं कर्तुं शक्ता भवन्ति, समर्था भवन्ति, यदा तत्र कर्म भवति, क्रिया भवति। अतः द्रव्यादिषु सत्स्वपि क्रियायाः अभावे न कार्यम् उत्पद्यते। अतः क्रियायाः एव हेतुत्वं तैः अंगीकृतम् इति टीकाकाराः वदन्ति। द्रव्यगुणादेः अपि अनभिव्यक्तस्य अहेतुत्वात् अभिव्यक्तिरूपक्रियायाः सर्वत्र अपेक्षा भवति। अभिव्यक्तिरूपा क्रिया एव वस्तुतः हेतुः अस्ति। कार्येन सह क्रियायाः एव अन्वय व्यतिरेकानुविधायित्वात् क्रियासत्वे कार्यं, क्रियायाः अभावे कार्याभावः। तो क्रियायाः इति तो उक्तं कारिकायां, किन्तु हेतुरूप क्रियायाः इति वचनेन क्रियाशब्दस्य हेतुपरत्वम् अर्थात् क्रियायाः एव हेतुत्वम् अत्र सूचितम्। तो हेतुरूप क्रियायाः निषेधेपि तत्फल प्रकाशनं क्रियायाः फलस्य अर्थात् कारणस्य
फलस्य प्रकाशनं वर्तते। विभावना फल व्यक्ति यत्र व्यक्ति शब्दस्य अर्थ प्रकाशनं बोधनं शब्देन प्रतिपादनम् इत्यर्थः अभिप्रेतः अस्ति। विभावना इति नाम वर्तते अस्य अलंकारस्य, यत्र हि विशेष रूपेण भाव्यते ज्ञायते। कः कि क्रिया कारणस्य अभावः यत्र प्रतिपादितः, कार्यस्य उत्पत्तिः उक्ता, तर्हि कार्यस्य उत्पत्तेः कारणं किं वर्तते? तो कारणं यत्र विशेष रूपेण विभावनीयं भवति, भावनया विशेष रूपेण ज्ञातव्यं भवति कि कारणाभावे तु कार्यं नैव भवति, कस्यचित् कारणस्य अत्र अभावः भवेत्, किन्तु तस्य कार्यस्य कारणान्तरम् अपि किञ्चित् वस्तुतः स्यादेव, ततः एव कार्यम् अत्र जातम् इति प्रतिपादितम् अप्रमत्तेन वक्त्रा कविना। अतः कार्यजनकस्य कारणस्य अत्र विभावनात्, विशेष रूपेण भावनात्, भावनया बोधनात् अस्य अलंकारस्य विभावना इति नाम अन्वर्थं वर्तते इति। विभावना पदस्य निर्वचनार्थः योगार्थः वर्तते। टीकायां लिखितं वर्तते विभावयति कारणान्तरम् अप्रसिद्ध कारणं यह अलंकारः विभावयति। अप्रसिद्धं तत्कारणं भवति किं? यत् कारणं विदग्धमात्र बोध्यं भवति, सर्वे सूक्ष्मदृशः एव ज्ञातुं शक्नुवन्ति, न तु स्थूलदृशः। स्थूलदृशस्तु उपरि ज्ञात्वा विचारयन्ति कि आश्चर्यं वर्तते, कारणं विनैव कथं कार्यं जातं, किन्तु विदग्धाः ये सन्ति तत्र उत्पद्यमानस्य कार्यस्य अप्रसिद्धं सूक्ष्ममतिवेद्यं कारणं विभावयन्ति, जानन्ति। अतः कारणांतर कल्पनात्, कारणांतर भावनात्, विभावनात् अयम् अलंकारः विभावना इति व्यपदिश्यते। उदाहरणं दीयते। कुसुमितलताभिरहताप्यधत्त रुजम् अलिकुलैरदष्टापि परिवर्तते स्म नलिनी लहरीभिः अलोलितापि अघूर्णत सा। अत्रापि कस्याश्चन विरहिण्याः वर्णनं वर्तते, तस्याः का दशा वर्तते इति उच्यते। सा विरहिणी अधत्त धृतवती धारयति स्म। किं धारयति? रुजं, पीडां धारयति। तत्र पीडायाः हेतुः भवति आघातः। यदि दंडेन अन्येन केनचन पदार्थेन कश्चित् यदि आहन्यते, तर्हि आघातः तां पीडयति। तो रुजायाः कारणं वर्तते पीडा। अत्र उक्तं यदि विरहिणी नायिका वर्तते, तर्हि तस्याः उपरि आघातः लौहदण्डेन तु न संभवति। अतः उच्यते
कुसुमितलताभिः कुसुमिताः संजातानि कुसुमानि यासु ताः कुसुमिताः याः सन्ति लताः ताभिः कुसुमिताभिः लताभिः आहतापि अप्रहृतापि सारुजम् अधत्त। अत्र कुसुमितलताभिः हननं वर्तते रुजायाः कारणं, किन्तु आहता इति नय शब्देन कुसुमितलता कर्णक हननस्य अभावः प्रतिपादितः। कुसुमितलताभिः हनन रूपस्य कारणस्य अत्र अभावः वर्णितः। तथापि पीड़ा प्राप्ति रूपं पीड़ा रूपं रुजा रूपं कार्यम् अत्र उत्पन्नं तस्याः इति वर्णितं वर्तते। एवं यदा भ्रमराः दशन्ति, यदि कश्चित् गच्छति, भ्रमराः मस्तकोपरि इतस्ततः आगच्छन्ति, तदा भ्रमरदंशभयात् शरीरस्य परिवर्तनं भवति, पार्श्वपरिवर्तनं भवति। किन्तु अत्र वर्णितं वर्तते अलिकुलैः भ्रमरसमूहैः अदष्टापि दंशाभावेपि सा नायिका परिवर्तते स्म, पार्श्वपरिवर्तनं करोति स्म, भूयः भूयः पार्श्वपरिवर्तनं करोति। भ्रमरदंशे सति तु भ्रमरदंशात् आत्मानं त्रातुं पार्श्वपरिवर्तनं समीचीनं भवति, किन्तु तथा नास्ति। अलिकुल कर्तृक दंशरूप क्रियायाः अभावेपि सा परिवर्तते, पार्श्वपरिवर्तनं करोति। एवं कारणाभावेपि पार्श्वपरिवर्तन रूपं कार्यं वर्णितम्। एवमेव नलिनी लहरीभिः, नलिनी या वर्तते, या पुष्पिन्यः पुष्करिण्यः सन्ति, तो नलिनीनाम् अथवा नलिन्याः लहरीभिः लहरैः सा अलोलिता वर्तते, अचालिता वर्तते, तथापि सा अघूर्णत, सा भ्रांता वर्तते। यदि कश्चित् चक्रे स्थाप्य वृत्ताकारेण भ्राम्यते, तर्हि तस्य मस्तिष्कस्य भ्रमणं भवति, घूर्णनं भवति तस्य मनसः। तो ऐसा नलिनी लहरीभिः अलोलिता वर्तते, अचालिता अभ्रामिता वर्तते, तथापि सा अघूर्णत सा घूर्णनं प्राप्तवती। एवं अत्र कुसुमितलताभिः हनन रूपा जा क्रिया, जा हेतु रूपा हनन रूपा क्रिया वर्तते, तस्याः अभावेपि पीड़ा रूपस्य कार्यस्य उत्पत्तिः वर्णिता। एवं अलिकुल कर्तृक दंश रूप क्रिया या वर्तते हेतु रूपा, तस्याः अभावेपि परिवर्तन रूपम् अत्र कार्यं वर्णितं वर्तते। एवं नलिनी लहरी कर्तृक चालना भावेपि चालन रूपा या क्रिया वर्तते हेतुभूता, तस्या अभावेपि अत्र
नायिकायाः घूर्णनं तस्याः मनसः भ्रमणम् अत्र वर्णितम् अस्ति। एवं लताहननं पीडा हेतुः अस्ति, भ्रमरदंशः परिवर्तन हेतुः अस्ति, तरंग संबंधः यः वर्तते स घूर्णनस्य हेतुः अस्ति, कारणम् अस्ति। तेषां हेतूनाम् अभावेपि तेषां कार्याणि यानि सन्ति रुजा परिवर्तन घूर्णन रूपाणि यानि कार्याणि सन्ति तेषां यत्र प्रकाशनं शब्दद्वारा प्रकाशनं कविना कृतम्। अत्र विरोधः पूर्वम् आभासते कि कारणाभावेपि कथम् एतत् कार्यं निष्पन्नं। यः वक्ता वर्तते मन्ये उन्मत्तः अस्ति, किन्तु अत्र ये विदग्धाः ये सहृदयाः सन्ति ते कारणं विभावयन्ति कि विरहातिशयः वर्तते, तो विरहातिशयः यदा भवति अतिसन्तापः भवति तदा विरहातिशयेन ऐसा पीड़ाम् अनुभवति। तो पीड़ायाः कारणं पार्श्वपरिवर्तनस्य कारणं घूर्णनस्य कारणं मनोभ्रमणस्य कारणम् अत्र विरहातिशयः वर्तते। स हेतुः अत्र विभावनीयः भवति। अतः अत्र विभावनालंकारः भवति। एवं मम्मटेन क्रियायाः प्रतिषेधेपि फलव्यक्तिः विभावना इति यस्याः लक्षणं विहितं कारणाभावेपि कार्यस्य कार्योत्पत्तेः प्रकाशनं बोधनं वर्तते विभावना। इत्थम् अद्य अलङ्कारद्वय विषये प्रतिपादितं। तत्र वर्तते आक्षेपालङ्कारः, यत्र कथयिष्यमाणस्य उक्तस्य वा विषयस्य विशेषम् अभिधातुं निषेधाभासः भवति। स निषेधाभासः एव आक्षेपः वर्तते। एवं क्रिया या वर्तते हेतुः कारणं यत् वर्तते तत्कारणस्य अभावेपि कार्यस्य कार्योत्पत्तेः प्रकाशनं भवति विभावना। यत्र कारणं तु कार्योत्पत्तेः किंचित् भवत्येव तत् विशेष रूपेण विभावनीयं भवति। इत्थम् अद्य अलङ्कारद्वयं काव्यप्रकाशे यत् वर्तते तद् विषये किंचित् प्रतिपादितम्। अद्य एतावदेव। पुनः अग्रिमे दिने अग्रिमः अलङ्कारः यः वर्तते विभावना वैपरीत्यलक्षणः विशेषोक्ति नामालङ्कारः वर्तते। तद्विषये विचारयिष्यते। अद्य एतावदेव।